रेकॉर्डिंग स्टार्ट करोति वा? कृतं स्वामीजी, मुद्रणमारब्धम्। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः देवायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। पंचत्रिंशत्तमश्लोकतः उच्चारणं कुर्मः। ब्रह्मण्यवस्थिता माया ब्रह्मण्यवस्थिता माया विक्षेपावृत्तिरूपिणी विक्षेपावृत्तिरूपिणी आवृत्त्याखण्डतां तस्मिन् तस्मिन् जगज्जीवौ प्रकल्पयेत् जगज्जीवो प्रकल्पयेत् जीवोऽधीस्तश्चिदाभासः जीवो धीस्तभासः भवेद्भोक्ता हि कर्मकृत् भोक्ता हि कर्मकृत् भोग्यरूपमिदं सर्वम् भोग्यरूपमिदं सर्वं जगत्स्यात् भूतभौतिकम् जगत्भौतिकम् अनादिकालमारभ्य अनादिकालमारभ्य मोक्षात् पूर्वमिदं द्वयम् मोक्षात्पूर्वमिदं द्वयम् व्यवहारे स्थितं तस्मात् व्यवहारे उभयं व्यावहारिकम् व्यावहारिकम् चिदाभासस्थिता निद्रा क्षेपावृत्तिरूपिणी विक्षेपावृत्तिरूपिणी आवृत्य जीव जगति
आवृत्य जीव जगति पूर्वे नूत्ने तु कल्पयेत् पूर्वे नूत्ने तु कल्पयेत् एवं पूर्वं पूर्वस्मिन् श्लोके उक्तं यथा समष्टि जगत् वर्तते अधिष्ठानं ब्रह्म यदस्ति सर्वव्यापकं ब्रह्म मायाशक्त्या तदेव सर्वव्यापकं ब्रह्म सर्वेषां कृते आवृतं भवति। सर्वजीवानां कृते सकलजीवानां कृते सकलोपाधिनां कृते आवृतं तदेव ब्रह्म नावगम्यते। यद्यपि विद्यते अस्ति परन्तु नावगम्यते नानुभूयते इति। परं विचारेण अवगम्यते, विचारेण अनुभूयते। यथा यदा माया विचारः क्रियते, परमेश्वरः शक्ति विचारः क्रियते, मायायाः कार्यं जगत् सर्वं विचार्यते, तदा एतत् जगत् स्वाभाविकम् एवमेव तु जातं नास्ति। कश्चन कर्ता निश्चयेन भवेत्। जगतः यः कर्ता सः सर्वज्ञः एव भवेत्। अतः परमात्मा इति तदा निश्चीयते। एवं वेदादि द्वारा उपनिषद द्वारा बोधं प्राप्य सर्वैः अवगम्यते इति। यथा तदेकं माया ब्रह्म आवृत्य परमात्मानं आवृत्य पुनः एतत् जगज्जीवौ सर्वं प्रकल्पयति, एवमेव उपाधिरपि प्रत्येकमपि उपाधि जीवोपाधिरपि जीवः अपि तदपि स्वस्य एकं जगत् कल्पयति। तत् कथमिति स्वप्नः अथवा नेत्रे निमील्य उपविश्य अपि बहुविध कल्पनाः क्रियन्ते। एतत् सर्वमपि तेन इत्युक्ते तया मायया मायाशक्त्या अविद्यया एव क्रियते। एषा एव अविद्या अत्र या निद्रारूपेण तथा निद्रावस्थायां विद्यमाना इयं शक्तिः इयं विद्या किं करोति? एषा अपि विक्षेपरूपिणी आवृत्तिरूपिणी च वर्तते। अर्थात् व्यावहारिकं जीवं सर्वमपि आच्छाद्य आवृत्य किं करोति? तत्र एव काल्पनिकं जगत् रचयति। अतः आवृत्य जीव जगति अर्थात जीवं च पुनः एतत् जगच्च आवृत्य किं करोति? नूत्ने अर्थात नूतनं जगत् कल्पयति। न केवलं जगत् कल्पयति, जीवान् च कल्पयति। विविधान् विविधोपाधिपूर्वकान् जीवान् अपि कल्पयति इति। इदानीम् एषा या कल्पना सा कीदृशी अस्ति? स्वाभाविकतया एवम् उच्यते माया एतस्याः एव सर्वमपि कार्यमस्ति। स्थूलप्रपञ्चं सर्वं यत्किमपि पश्यामः मायायाः कार्यं, सूक्ष्मप्रपञ्चमपि यत्किमपि पश्यामः मायायाः कार्यं, सूक्ष्मप्रपञ्चेषु स्वप्नादिषु अपि तत्र तस्मिन् काले यत् स्थूलमिव प्रतीयते तत्सर्वमपि मायायाः एव कार्यमिति। अतः सामान्यतः स्वाप्निकं जगत् यदस्ति तत् एवं जगत् भवति। अर्थात सप्तनिमेषाणाम् इत्युक्ते 7 सेकंड्स न तु मिनिट। 7 सेकंड्स इति स्वप्नाः भवन्ति सर्वेषां। सप्तक्षणानां फलानां स्वप्नाः भवन्ति। तेषु एव
अस्माभिः किं किं विरच्यते किं किं क्रियते इति अस्माकं स्वानुभूतिरेव अस्ति। अतः तत्सर्वं क्षणिकम् एव इति, इत्युक्ते क्षणिकं यत्किमपि जातं सर्वमपि मिथ्या एव इति एतत् पुनः अग्रिमश्लोकद्वारा निर्दिशति आचार्यः। श्लोकं पश्यामः। प्रतीतिकाल एवैते प्रतीतिकाल एवैते तत्त्वात् प्रातिभासिके प्रातिभासिके न हि स्वप्नबुद्धस्य नहि स्वप्नप्रबुद्धस्य पुनः स्वप्ने स्थितिस्तयोः पुनः स्वप्ने स्थितयोः नहि स्वप्नप्रबुद्धस्य पुनः स्वप्ने स्थितयोः। अत्र तृतीये चरणे एकम् अक्षरं न्यूनम् अस्ति। न हि स्वप्नबुद्धस्य इति पश्चात् 8 अक्षराणि अपेक्षितानि, अतः प्र इति एकम् अक्षरं योजयतु। न हि स्वप्नप्रबुद्धस्य। कदाचित् सर्वेषु पुस्तकेषु तथा न स्यात्, अत्रैव स्यात्। न हि स्वप्नप्रबुद्धस्य। प्रतीतिकाले एव एते स्थितत्वात् प्रातिभासिके न हि स्वप्नप्रबुद्धस्य पुनः स्वप्ने स्थितिः तयोः इति पदच्छेदः। प्रतीतिकाले एव स्थितत्वात् एते प्रातिभासिके स्वप्न प्रबुद्धस्य पुनः नहि तयोः पुनः स्वप्ने नहि तयोः स्थितिः इति अन्वयः। प्रतीतिकालः इत्युक्ते काल्पनिकः प्रातिभासिकः इति। प्रातिभासिकः कालः प्रतीतिकालः इत्युक्ते तस्मिन् समये प्रतीयते परन्तु नैव अस्ति इत्यर्थः। यथा रज्जुसर्पः, सर्पः तत्र प्रतीयते परन्तु सः सर्पः न तु वास्तविकः, प्रातिभासिकः। तद्वत् स्वप्नस्यपि स्थितिः अस्ति। स्वप्नः अपि न तु वास्तविकः, प्रातिभासिकः अस्ति। कथं प्रातिभासिकः अस्ति एतदर्थम् अत्र बोधयति आचार्यः। यतो हि स्वप्नकाले एव स्वप्नव्यवहाराः तिष्ठन्ति। यदा स्वप्नं पश्यन्तः भवामः स्वप्ने वयं प्रवृत्ताः भवामः, तदानीम् अस्माकं स्वप्नविषयदृष्ट्या तद्वत् तत्र अस्माकं वृत्तिः भवति, व्यवहारः भवति, अस्माकं तत्र प्रवृत्तिः भवति। किमपि कुर्वन्तः भवामः अथवा कारयन्तः भवामः, कुत्रापि गच्छन्तः भवामः अथवा पश्यन्तः भवामः, सर्वमपि तत्र तस्मिन् काले एव भवति। अतः सः कालः तु सर्वदा नास्ति।
कदाचित् कदाचित् किं यथा उच्यते खलु सप्तक्षणानामेव कालः अधिकाधिकं कदाचित् क्षणद्वयं क्षणत्रयम् अथवा चत्वारि पञ्च वा क्षणानि अनन्तरं पुनः जागरणं भवति। जागरणं भवति इदानीं कल्पयन्तु रात्रौ शयनं कृतं किञ्चित् कालानन्तरमेव स्वप्नः आरब्धः पुनः स्वप्नः गतः जागृतिः प्राप्ता एव अस्ति शयानः भवामः निद्राधीनाः भवामः पुनः स्वप्नः आगच्छति। यदा पुनः स्वप्नः आगच्छति तदा पूर्वदृष्टः स्वप्नः अग्रे अनुवर्तते इति नास्ति। पूर्वदृष्टः स्वप्नः तु कुत्रचित् गतः भवति अपरः स्वप्नः आगच्छति तावदेव न। कदाचित् स्वप्नानां सूक्ष्मतया विचारं कुर्मः तर्हि एकस्मिन् स्वप्ने एव अपरः स्वप्नः अपि आगच्छति। तस्मिन्नेव स्वप्ने द्वितीयः स्वप्नः तस्मिन्नेव द्वितीये अर्थात् एकः स्वप्नः तु नैरन्तर्यं प्रचलति निरन्तरमस्ति तत्र अपरः स्वप्नः अपि निरन्तरतां प्राप्नोति तत्रैव कदाचित् तृतीयः स्वप्नः अपि आगच्छति। अतः जागरणानन्तरं बहूनां सम्भ्रमः भवति अनुसन्धानं न लभ्यते स्वप्नत्रयस्य किं किमिति स्वप्नद्वयस्य परन्तु स्वप्नः एव अतः किं तदर्थं बहु किं चिन्तनीयम्। एवं एते ये स्वप्नाः सन्ति ते स्वप्नाः पुनः एकवारं स्वप्नः गतश्चेत् पुनः आगतः स्वप्नः अपि द्वौ अपि स्वप्नौ समानौ न भवतः इत्युक्ते पुनः अग्रे तथैव व्यवहारः न भवति इति तात्पर्यम्। अतः तदर्थं किमुच्यते स्वप्नप्रबुद्धस्य किमुच्यते स्वप्नप्रबुद्धस्य यः एकवारं स्वप्नात् प्रबुद्धः जागृतः पुनः तस्य पुनः स्वप्ने स्वप्ने एव पुनः यदि स्वप्नं पश्यति इत्युक्ते एतत्तु अहम् एकस्मिन् दिने एव कतिविध स्वप्नाः भवन्ति तस्य उदाहरणं वदामि। कदाचित् अद्य एकः स्वप्नः दृष्टः अपरेद्युः अपरः स्वप्नः दृष्टः द्वितीये दिने तदानीमपि द्वयोः स्वप्नयोः समानता न तिष्ठति। अतः एकस्मिन् दिने एव एकस्यां रात्रौ एव दृष्टाः स्वप्नाः अथवा दिनम् अतीतं पुनः अग्रिमरात्रिः तत्रापि स्वप्नः दृष्टः चेत् शयनसमये निद्रा केचन तु दिवा निद्रामपि कुर्वन्ति दिवेपि दिवा स्वप्नः अपि भवति भिन्नः विषयः। परन्तु यदा अपि स्वप्नः भवति एकः स्वप्नः समाप्तश्चेत् इत्युक्ते जागरणं जातं चेत् पुनः निद्रा स्वप्नद्वयं समानतया अग्रे तथैव अनुवर्तते इति नास्ति सीरियल् इव धारावाहिकमिव तथा नास्ति। अतः पुनः स्वप्ने तयोः स्थितिः न भवति। तयोः इत्युक्ते द्वयोः स्वप्नयोः पुनः तथैव स्थितिः न भवति। तयोः स्थितिः न भवति इत्युक्ते तयोः जीवजगतोः ते एव जीवाः तदेव जगत् तत्र न भवति इत्युक्ते स्वप्ने पुनः स्वप्नः आगतः इत्युक्ते अपरः एव स्वप्नः अस्ति। अपरः स्वप्नः अस्ति इत्युक्ते स्वप्नः अपरः अस्ति परन्तु स्थानं तदेव अस्ति अर्थात् स्थानानाम् अनुवर्तनमिति तदपि नास्ति। जीवानां पात्राणाम् अनुवर्तनमिति तदपि नास्ति। कदाचित्
किंचन पात्रम एकमेव भवितुमर्हति स्वप्ने, परंतु सर्वमपि एकमेव तदेव यथा पूर्वमासीत् तद्वतेव इति न संभवति। अतः स्वप्न विषये उच्यते जागृत व्यवहार दृष्ट्या एव स्वप्न व्यवहाराः तथैव कल्पिताः भवन्ति इति पूर्वम् अस्माभिः पठितं दृष्टम्। आहत्य तयोः अर्थात् जगज्जीवयोः जगतः च जीवस्य च सा एव स्थितिः न भवति, या स्थितिः आसीत् सा एव न भवति इति सर्वेषाम् अनुभवः। तात्पर्यं किम्? एतेन किं बोद्धव्यं भवति? अयं स्वप्नकालः प्रातिभासिकः काल्पनिकः एव, काल्पनिकः प्रातिभासिकः एव अयं स्वप्नकालः। वयम् अस्माकं सर्वेषां कृते अयं स्वप्नः सुस्पष्टः, अतः स्वप्नस्य उदाहरणम् अधिकृत्य व्यावहारिकस्य अपि तत्र तुलना करणीया। तेन अस्माकं बोधः भवति यत् व्यावहारिकमपि तद्वदेव अस्ति यथा स्वप्नस्य इति अग्रे वदिष्यति, तस्मिन् विषये अग्रे चर्चयामः। इदानीम् एषः यः स्वप्नः अस्ति, स्वप्नकालः प्रातिभासिकः स्वप्नः, स्वप्नसमये अयं कल्पकः अर्थात् स्वप्नद्रष्टा कथं विचारयति? बहूनां स्वप्नसमये भयं भवति खलु। निद्रायां यदा स्वप्नः आगच्छति, भोजनं कृत्वा स्वप्नः कृतः चेत् बुभुक्षितः भवति खलु। बुभुक्षितः भवति, भोजनाय सः प्रयासं करोति, भोजनं प्राप्तुं भोजनं करोति, खादति, तत्रापि क्षुधा तृप्तिः भवति खलु। तस्मिन् समये तस्य क्षुधा तृप्तिः तेन अनुभूयते, अनुभूयते इत्युक्ते तस्य कृते तद् सत्यमेव न तु मिथ्या। एवं दृष्टान्तमधिकृत्य यदि कश्चन पृच्छति स्वप्नकाले तस्मिन् समये यदस्ति तत्तु सर्वं सत्यमेव खलु इति प्रश्नः चेत् अग्रे उत्तरं वदति। प्रातिभासिकजीवो यः प्रातिभासिकजीवो यः तज्जगत्प्रातिभासिकम् तज्जगत्प्रातिभासिकम् वास्तवं मन्यतेऽन्यस्तु वास्तवं मन्यते यस्तु मिथ्येति व्यावहारिकः। व्यावहारिकः प्रातिभासिकजीवो यः तज्जगत्प्रातिभासिकम् वास्तवं मन्यते यस्तु व्यावहारिकः। कथं स्पष्टमत्र उक्तमस्ति, सरलमेव। पदच्छेदः प्रातिभासिकजीवः यः तज्जगत् प्रातिभासिकम् वास्तवं मन्यते अन्यः तु मिथ्या इति व्यावहारिकः। प्रातिभासिकजीवः यः, यः प्रातिभासिकजीवः वर्तते, तस्य प्रातिभासिकजीवस्य जगत् प्रातिभासिकम्। इत्युक्ते एकः अन्यः इति कुर्मः चेत् प्रथमः एकः, एकः इत्युक्ते
व्यावहारिकं प्रातिभासिकम् इति द्वयम्। इदानीं प्रकरणं प्रातिभासिकस्य अस्ति, तर्हि प्रातिभासिकः जीवः। प्रातिभासिकं जगत् यदस्ति तज्जगत् किं मन्यते? वास्तवं मन्यते। अन्यः इत्युक्ते व्यावहारिकः जीवः तद्यत् प्रातिभासिकं जगत् अस्ति तज्जगत् मिथ्या इति मन्यते। एवम् अन्वयः कथं भवेत्? यः प्रातिभासिकः जीवः तज्जगत् प्रातिभासिकं वास्तवं मन्यते। तत्र अध्याहारेण ज्ञातव्यं यः प्रातिभासिकः जीवः सः तस्य तज्जगत् वास्तवं मन्यते। अन्यः यः व्यावहारिकः जीवः सः तत् मिथ्या मन्यते। मिथ्या इति एवम् अन्वयक्रमः अस्ति। इदानीं बहु सरलमस्ति, अस्माकं सर्वेषां कृते एतत्तु प्रत्यक्षमस्ति। एतस्मिन् विषये बहु चर्चायाः आवश्यकता नास्ति। स्वप्नकाले यत् जगत् अस्ति तज्जगत् किम्? स्वाप्निकं जगत्, अर्थात प्रातिभासिकं जगत् अस्ति, काल्पनिकं जगत् अस्ति। यत् एतत् प्रातिभासिकं जगत् अस्ति तत् प्रातिभासिकं जगत् तस्मिन् समये ये जीवाः सन्ति, यः जीवः सः अपि प्रातिभासिकः एव। यस्मिन् काले यः जीवः सः जीवः तत्कालस्य खलु। यस्मिन् लोके यः जीवः सः जीवः तल्लोकस्य खलु। देवलोकस्य जीवः देवः, मर्त्यलोकस्य जीवः मनुष्यः। एवमेव अत्र अयं जीवः, अयं पुरुषः स्वप्नकाले यः व्यवहारं करोति सः स्वप्नकालस्य पुरुषः। जाग्रत काले यः व्यवहारं करोति सः जाग्रत कालस्य जीवः। अतः जाग्रत कालस्य जीवः स्वप्न कालस्य जीवः, जाग्रत कालस्य जीवः स्वप्न कालस्य जीवः। सः यः जीवः अस्ति सः जीवः द्वयमपि स्मरति, द्वयमपि जानाति, द्वयोः अनुभवं प्राप्नोति। अतः जगत् भिन्नं, कालः भिन्नः, तत्र सर्वापि रचना सर्वमपि भिन्नं यद्यपि पृथक् अस्ति तथापि जीवः यः अस्ति मूलभूतः सः जीवः तु इत्युक्ते आत्मदृष्ट्या तु एकः एव अस्ति। अतः पूर्वम् अस्माभिः यथा विचारितं जाग्रत व्यवहारस्य अहं, स्वप्न व्यवहारस्य अहं, जाग्रत स्वप्न व्यवहार द्वयं यदा नास्ति, निद्रा काले यस्मिन् समये एकोपि व्यवहारः नास्ति, न स्वप्न व्यवहारः न जाग्रत व्यवहारः, नास्ति व्यवहारः इत्यस्य अनुभवकर्ता अपि अहम्। अतः आत्मा तु सः पुरुषः एक एव इति। परन्तु जाग्रत काले ये व्यवहाराः इत्युक्ते इदानीं अहं पाठयन् अस्मि, भवन्तः सर्वे मम पुरतः सन्ति, एषः अयं व्यवहारः। स्वप्नकाले, निद्राकाले यदि अहं स्वप्नं पश्यामि तर्हि तस्मिन् समये ये केऽपि भविष्यन्ति ते उदाहरणरूपेण यदि तदानीमपि अहं पाठयन्नेव अस्मि इति चिन्तयति चेत् भवन्तः सर्वे तु स्वस्वकार्ये व्यापारे मग्नाः सन्ति, परन्तु तस्मिन् काले मम कक्षायाम् उपस्थिताः सन्ति। अतः सर्वेषां रूपद्वयं तु नास्ति। तेन किं बोद्धव्यं भवति?
स्वप्न काले यदा अहं कक्षां कुर्वन्नस्मि स्वीकुर्वन्नस्मि पाठयन्नस्मि तर्हि तस्मिन् समये विद्यमानाः भवन्तः सर्वे अपि मम एव कल्पना मया एव रचिताः भवन्तः सर्वे इति तात्पर्यम्। अतः यत् प्रातिभासिकं जगत् अस्ति तत् प्रातिभासिकं जगत् इति पश्यामः चेत् तस्मिन् समये यदि हम पाठयन्नस्मि यदि नागलक्ष्मी भगिनी प्रश्नं पृच्छति तर्हि अहम् उत्तरं वदामि खलु। अतः तस्मिन् समये नागलक्ष्मी भगिन्याः समाधानं भवति, अहं च तत्र समाधानं कारयामि, संशय निवारणं करोमि। अतः तत् कृते भवति तस्मिन् काले वास्तविकं भवति। यदि तस्मिन् काले वास्तविकं न भवेत् तर्हि कस्यापि भयं किमर्थं भवेत्। निद्रायां सर्पं दृष्ट्वा भयः, निद्रायां सिंहं दृष्ट्वा भयः, निद्रायां कुत्रचित् पतितवान् इति भयः। अतः निद्रायामपि भयं प्राप्नोति। एवं चेत् तस्मिन् काले तत् सत्यम् इति प्रतीयते इति तात्पर्यम्। अतः प्रातिभासिकः जीवः तस्मिन् काले प्रातिभासिकं व्यवहारं सर्वमपि सत्यमेव इति चिन्तयति इति स्पष्टम्। इदानीं तद्विपरीतं यः व्यावहारिकः जीवः अस्ति सः व्यावहारिकः जीवः व्यावहारिकः जीवः इति बहुवधिकं चिन्तनम् अकृत्वा वयमेव यदा स्वप्नं पश्यामः तदा अस्माकं स्वप्नव्यवहारः, स्वप्नसमाप्ति अनन्तरम् अस्माकं पुनः सः व्यवहारः स्वप्नव्यवहारः तु न भविष्यति। सः व्यवहारः जागृत व्यवहारः भविष्यति। अतः जागृत काले स्वप्नकालस्य स्मरणं भवेत्। यदा स्मरणं भवति तदा सः व्यवहारः इत्युक्ते तस्मिन् काले कश्चन शल्यक्रियां कारयति, स्वस्थः भवति स्वप्ने, तदा जागृत अवस्थायां पुनः तस्य शल्यक्रियायाः आवश्यकता भवति उत न भवति। यदि स्वप्ने शल्यचिकित्साकारिता स्वस्थः अभवत् इदानीं तस्य यः रोगः आसीत् सः रोगः गतः। अनन्तरं व्यवहारकाले पुनः तस्य ऑपरेशन आवश्यकं न भवेत्, शल्यक्रिया आवश्यकी न भवेत्। न भवेत् एव। तस्य रोगः अस्ति वा? रोगः अस्ति रोगः चेत् तस्य शरीरे रोगः अस्ति चेत् आवश्यकं जागरित्री। इदानीं रोगः अस्ति इति चिन्तयतु, यतोहि रोगः अस्ति तस्य मनः तस्मिन्नेव चिन्तयति कथं निराकरणं करणीयं, किं करणीयम् इति चिन्तयन् स्वप्ने सः उपायं प्राप्नोति। स्वप्ने पुनः तस्य शल्यचिकित्सा भवति, वैद्यं प्राप्नोति। इदानीं पुनः जागृतः भवति तदा जागृत अवस्थायां शल्यचिकित्सायाः आवश्यकता अस्ति वा? आम्, निश्चयेन। तस्य इदानीम् अहमेव जागृत व्यवहारकर्ता स्वप्न व्यवहारकर्ता इति चिन्तयतु। इदानीं स्वप्न व्यवहारकर्ता स्वप्नकाले सर्वं मम कृते सत्यम् इति आसीत् खलु। इदानीं जागृत अवस्थायां स्वप्न व्यवहारः सर्वः मम कृते किं सत्यमस्ति? अतः तदेव वदति
व्यावहारिकः जीवः। इदानीम् अहमेव मम रोल् द्वयमस्ति। स्वप्नकालस्य जीवः इत्युक्ते प्रातिभासिकः जीवः, व्यवहारकालस्य जीवः इत्युक्ते व्यावहारिकः जीवः। अतः प्रातिभासिकः जीवः प्रातिभासिककाले यदा सर्वं सत्यमिति मन्यते स्म, इदानीं सः एव जीवः तस्मिन् काले जातं सर्वं किं मन्यते? मिथ्या इति मन्यते। मिथ्या मन्यते इत्युक्ते मिथ्यामन्ता जीवः व्यावहारिकः। अतः किमुच्यते? अन्यः इत्युक्ते अन्यः यः व्यावहारिकः जीवः अस्ति सः जीवः प्रातिभासिककाले यज्जातं सर्वमपि जगत् किं मन्यते? मिथ्या इति मन्यते। मिथ्या इति मन्यते इत्युक्ते व्यवहारं सत्यं, प्रातिभासिक व्यवहारः मिथ्या इति मन्यते। स्पष्टम्? इदानीं तस्य पुरतः का स्थितिः अभवत्? प्रातिभासिकं सर्वं मिथ्या, व्यावहारिकं सर्वं सत्यम्। इदानीं व्यवहारकाले वयं सत्यमिति चिन्तयामः खलु? अतः वचनं दत्तं चेत् पालनीयं, पालयामः। व्यवहारार्थं कार्यालयं गच्छामः, उदरपूर्त्यर्थं भोजनं कुर्मः। तदेव इदानीम् आचार्यः बोधयितुम् इच्छति, यथा तस्मिन् काले सत्यम् इति प्रतीयते स्म परन्तु मिथ्या। कथं मिथ्या अभवत्? जागरणानन्तरम्, अर्थात् बोध अनन्तरम्। यदा बोधः इत्युक्ते जागृतिः अभवत् तदा तथैव अयं व्यावहारिकम् अपि इत्युक्ते व्यावहारिकं जगत् अथवा व्यावहारिकः जीवः उभयमपि तादृशमेव अस्ति। भेदः कः अस्ति? निद्रातः जागृतः, इदानीं जागृतः नास्ति, इदानीम् अज्ञानम् अस्ति, अज्ञाननिवृत्तिः तस्य नास्ति। यदा अज्ञाननिवृत्तिः भविष्यति एतस्मात् अपि बहिः, तदा किं चिन्तयति? व्यावहारिकमपि सर्वं मिथ्या। एतदेव इदानीम् एवं पश्यामः चेत् परमात्मा सर्वजीवानां कृते स्वप्नं दत्त्वा बहु उपकारं कृतवान् अस्ति। स्वप्नविचारेण सर्वेषां वास्तविकविचारः सम्भवति। स्वप्नः अस्माकं सर्वेषां कृते दृष्टान्तमेव अभवत्। अतः दृष्टान्तं दृष्ट्वा दार्ष्टान्तम् अवबोद्धुं शक्नुमः। इदानीम् अग्रिमश्लोकद्वारा तस्मिन् विषये एव अग्रे अर्थात् प्रातिभासिक व्यावहारिक विषये एव उच्यते। श्लोकं पश्यामः। व्यावहारिक जीवो यः व्यावहारिकजीवो यः तज्जगत् व्यावहारिकम् तज्जगद्व्यावहारिकम् सत्यं प्रत्येति मिथ्येति सत्यं प्रतीयते मन्यते पारमार्थिकः। मन्यते परमार्थः व्यावहारिकजीवो यः
तद्व्यावहारिकम् सत्यं प्रत्येति मन्यते पारमार्थिकः। व्यावहारिक जीवः यः तज्जगत् व्यावहारिकम् सत्यं प्रत्येति मिथ्या इति मन्यते पारमार्थिकः। यः व्यावहारिक जीवः तज्जगत्, अत्र समासः अस्ति, तस्य जगत् तज्जगत्, अतः तस्य व्यावहारिक जीवस्य जगत्, तस्य व्यावहारिक जीवस्य जगत् तज्जगत्, अर्थात व्यावहारिक जीवस्य जगत् कीदृशमस्ति? व्यावहारिकम्। इदानीं व्यावहारिकं जगत् अस्ति, जगत् सत्यं प्रत्येति। अपरः यः अस्ति जीवः, अपरः कः इत्युक्ते पारमार्थिकः जीवः। यः पारमार्थिकः अस्ति सः किं मन्यते? मिथ्या इति मन्यते। अन्वयः, अन्वयेन एव अर्थः स्पष्टः भवति, स्पष्टः अस्ति। तथापि यथा प्रातिभासिक जीवस्य प्रातिभासिकं जगत् आसीत्, परन्तु प्रातिभासिकं तु स्वप्नकालः एव इति। स्वप्नकालः सर्वदा तु न तिष्ठति। तस्मात् यदा जीवः बहिरागच्छति, स्वप्नकालात् बहिरागच्छति, तदा तस्य जीवस्य बहिरागते सति यः कालः सः व्यवहारकालः अस्ति, व्यावहारिककालः अस्ति। यद्यपि स्वप्नकाले अपि व्यवहारः क्रियते स्म, तस्मिन् समये सः कालः एव तस्य कृते, तदानीं सः एवं न चिन्तयति स्म, किञ्चित् कालमत्र आगतवान् अस्ति, सम्यक् सर्वं स्वप्नं सर्वं कल्पयामि, अनन्तरं पुनः मया गन्तव्यमस्ति अग्रे व्यावहारिकं प्रति। एवं तस्य कल्पना अस्ति वा? चिन्तनमस्ति वा? तादृशी कल्पना, तादृशं चिन्तनं तस्य किमपि नास्ति। तस्मिन् समये तु तदेकमेव इति चिन्तयति। परन्तु जाग्रद अवस्थायां, जाग्रत काले किं चिन्तयति? मया एवं दृष्टम् निद्रायां स्वप्ने इति, यतः स्वप्नः वदति। इदानीं स्वप्नकालः मिथ्या इति तस्य बोधः अभवत्। प्राप्तम्, इदानीं किमपि कार्याय नास्ति। कदाचित् तस्मिन् काले महान् धनिकः आसीत्, इदानीं धनस्य कृते अन्यत्र गत्वा कार्यं करोति, अतः सर्वं समानं नास्ति एव। परम् इदानीं प्रतिदिनं निद्रां करोति, स्वप्नं पश्यति, जागरणं प्राप्नोति, जागृतः भवति, पुनः स्नानादिकं सर्वं कृत्वा व्यवहारार्थं गच्छति। अत्र तु व्यवहारः अनुवर्तते। स्वप्नकालस्य एकः स्वप्नः अपरस्वप्नेन सह यद्यपि न योज्यते स्म अथवा न युज्यते स्म, परमिदानीं तु अस्ति। एकः व्यवहारः समाप्तः, यावत् कार्यं समाप्तमासीत् ततः अग्रे कार्यं। रात्रौ इड्ली निमित्तं सज्जता कृता आसीत्, निद्रा स्वप्नः सर्वं समाप्य प्रातः स्नानादिकं कृत्वा पुनः अग्रे तदेव इड्ली स्वीकृत्य इड्ली निर्माणं करोति अथवा पृथक् इड्ली निमित्तं सज्जतां करोति। नास्ति, अनुवर्तते व्यवहारः। एवं व्यवहारकालस्य यः जीवः अस्ति, एतया दृष्ट्या पश्यामः चेत् सः जीवः व्यावहारिकः जीवः इति उच्यते। यः व्यावहारिकः जीवः अस्ति, तस्य व्यावहारिकजीवस्य तस्मिन् काले यदस्ति तत् सर्वमपि सत्यम् इति सः
चिन्तयति विचारयति तदनु व्यवहरति अतः सत्यं प्रत्येति सः जीवः। इदानीम् इतोपि एकः जीवः अस्ति यः पारमार्थिकः उच्यते। पारमार्थिकः इत्युक्ते यः परमम् अर्थं प्रयोजनं जानाति। परम प्रयोजनमस्ति आत्मज्ञानम्। यस्य आत्मनः बोधः अस्ति अर्थात अहं कः इति बोधः अस्ति। कः बोधः? अहं ब्रह्मास्मि इति बोधः अस्ति। अहं ब्रह्मास्मि इति बोधः तेन कथं प्राप्तः अस्ति? तत्र तत् त्वम् इति द्वयोः पदयोः सम्यक् विवेचनेन, पुनः विवेचनात् तत् अहम् इति ऐक्यबोधेन, तदहम् इति ऐक्यबोधेन तत् ब्रह्म अहमेव, अतः अहं ब्रह्मास्मि इति यदा बोधः अस्ति तदा ब्रह्मबोधद्वारा एव चैतन्यम् एव आत्मा इति अस्माभिः स्मरणीयम्। आत्मा इत्युक्ते चैतन्यम्। आत्मा इत्युक्ते चैतन्यम्। इदानीम् अयं जीवः आत्मानम् एव जीवभावम् आनयति। आत्मानं प्रति, आत्मानमेव अर्थात् आत्मानं प्रति जीवभावम् आनयति। अतः आत्मा आत्मानं जीवरूपेण पश्यति। अयं जीवः व्यवहारकाले व्यावहारिकः जीवः इति। अतः व्यावहारिकः जीवः व्यवहारकालस्य जीवं च व्यवहारं च उभयमपि सत्यम् इति मन्यते। परं यस्य बोधः अभवत्, ज्ञानम् अभवत्, सः पारमार्थिकः जीवः एवं नैव जानाति। किं जानाति स्वात्मानं? नाहं देहः, नाहं मनुष्यः, नाहं पुरुषः, नाहं स्त्री, नाहं वैश्यः, नाहं शूद्रः, नाहं क्षत्रियः, नाहं ब्राह्मणः। अहं कः? ब्रह्म चैतन्य मात्रमेव, अर्थात नित्य शुद्ध बुद्ध मुक्त स्वभावः यस्मिन् मयि नास्ति किंचनपि लेपः, असंगोहम्, अक्रियोहम्, निर्गुणोहम्, निराकारोहम्, आकारः, गुणः, क्रिया, धर्माः, जाति धर्माः एते सर्वे शरीरम् अधिकृत्य मयि आरोपिताः सन्ति, न तु तदहम् इति बोधः चेत् तस्य कृते तत्सर्वमपि मिथ्या एव अस्ति। अतः यः पारमार्थिकः जीवः अस्ति तस्य पारमार्थिकस्य जीवस्य कृते व्यावहारिकं जगत्, व्यावहारिकं जीवः अर्थात आत्मनि जीवत्व आरोपणं सर्वमपि आरोपणमात्रमेव अस्ति, सर्वमपि कल्पना मात्रमेव अस्ति, प्रतिभासः एव अस्ति, प्रातिभासिकमेव अस्ति इति सः मन्यते। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि धन्यवाद स्वामी।